यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवे वेदैशाङ्गपदाक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थितद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। तप्तहाटकके शान्ता ज्वलत्पावकले लोचना वज्राधिका नखस्पर्शा दिव्यसिंहं नमोऽस्तु ते। श्रीनृसिंहाय कुलदेवाय नमः। कुलदेवता की प्रसन्नता के लिए श्रीमद् भगवद गीता का छठा अध्याय। श्री भगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निरग्निर्न चाक्रियः यं सन्न्यासम् इति प्राहुर्योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मना प्रशान्तश्च परमात्मा समाहितः शीतोष्ण सुखदुःखेषु यथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाश्चन सुहृन्मित्रार्युदासीनं मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगे युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्योच्यतं नातिनीचं चैलाजिन कुशोत्तरं तत्र एकाग्रमनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद्योगम् आत्माविशुद्धये श्रमं कायशिरोग्रीवं धारयन्नचलं चिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्च नावलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनसंयममच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थाम् अधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनसंस्नतः न चाति स्वप्नशीलश्च जागृतो चैव चार्जुन युक्ताहारविहारश्च युक्तचेष्टश्च कर्मसु युक्तस्वप्नावबोधश्च योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते सदा यथा दीपो निवातस्थो नेङ्गते सोमपा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद्बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवाप्यं चित्तश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखं संयोगं वियोगं योगसञ्जितं न निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पपरवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरं मेद्बुद्ध्यार्दितिः गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् विनिचिन्तये यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्ये तद्धात्मन्येव वशं नये प्रशान्तं मनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति
तस्याहं न प्रणश्यामि न सा च मे न प्रणश्यति सर्वभूतस्थः स्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वथा सम्पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितां चञ्चलं मे मनः कृष्ण प्रमाथे बलवद्दृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च यद्गृह्यते असंशयात्मना योगो दुष्प्रापा इति मे मतिः पश्चात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्ट छिन्ना भ्राम्यो नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणापते श्री एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः त्वदन्या संशयस्यास्य चेता न हि उपपद्यते श्रीभगवानुवाच पार्थनेव नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चिदुर्गति तद्गच्छ श्रीभगवानुवाच पार्थनेव नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वते समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवते धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यत ते च ततो भूया संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते हवसोऽभ्यसः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धस्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानो ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तं तमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे संयमयोगो नाम षष्ठोत्सवः श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रताक्लेशनाशाय गोविन्दाय नमो नमः। अथ सप्तमोत्सवः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा निज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चियतति विशुद्धये यततामपि सिद्धानां कश्चिन्नामेति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारायति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो येदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारयाम् अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूते मणिगणा इव रसोऽहमप्सु कौन्तेय परभामस्मि सूर्योः प्रणवः सर्ववेदेषु शब्दके पौरुषं निषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिममताम् अस्मि तेजस्तेजस्विनाम्यहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु मे मयि। त्रिभिर्गुणमयैर्भावैर्भिः सर्वमिदं जगत् मोहितं नाभिजानाति मा वेद्य परमव्ययम् दैवी हि सा गुणमयी मम माया दुरत्यया
मामेवं ये प्रपद्यन्ते मायामेतां प्रतरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः मायया प्रतज्ञानासुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानीत्युक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थं अहं स मम प्रियः उदाराः सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आश्रिता सहि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति सह महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या यतः स्वया यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च तथा कामान् मयैवाभीतान्यतान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवेजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावं मजानन्तो ममाव्ययम् अनुत्तमं नाहं प्रकाशः सर्वश्च योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामज्जमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परां परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहविनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य ते ब्रह्म तद्विदुः कृष्णं मध्यात्मं कर्म चाखिलं साधिभूताधिदेवं मां साध्यगं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोत्सवः। श्रीकृष्णार्पणमस्तु। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रसादुदम्। ॐ अथाष्टमोत्सव अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं गेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्मसंज्ञितः अधिभूतं क्षरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहि देहिभिताम्बर अन्तकाले च मामेव स्मरन् मुक्ता कलेवरं यप्रियाति स मद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मयर्पिता मनो बुद्धिर्मामेवैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितार मनोरणीयासमनुस्मरेद्य सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णा तव सत्परस्ता प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विसन्ति यद्यतयो वीतरागा यद्दिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मनः प्राणं आतितो योगधारणम् ओमित्येकाक्षरं ब्रह्मा व्याहरन् मामनुस्मरन् यप्रियाति त्यजन् देहं स याति परमां गतिम् अन्यन्यचेतः सत्तं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्थ नित्युक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः सत्सिद्धिं परमां गताः आब्रह्म भुवनान् लोका पुनरावर्तिनोऽर्जुन मामुपेति तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं महद्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्यागमे प्रलीयन्ति तत्रैवाव्यक्तसंज्ञके भूतग्रामा स एवायं भूता भूता प्रलीयते
रात्यागमेव सा पार्था प्रभवत्यहरागमे पर तस्मात्तु भावोऽन्यो व्यक्तो व्यक्ता सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षरयुक्तो युक्तस्तमाहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषा सा परा पार्था भक्त्या लभ्यस्त्वनन्यया यस्यन्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्ति मावृत्तिं चैव योगिनः प्रियाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्ला क्षणमासा उत्तरायणं तत्र प्रियाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिचता कृष्ण क्षणमासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगे प्रापि निवर्तते शुक्लकृष्णे कति हेति जगतः शाश्वती मते एकया यात्यनावृत्तिं मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भव अर्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानुपैति चाद्यम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषदो ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ब्रह्मयोगो नामाष्टमोत्सवः श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ नवमोत्सवः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे सुवात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्तानि सर्वभूतानि न चाहं ते स्वस्थितः न च मत्तानि भूतानि पश्य मे योगमेश्वरं भूतभिन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवश्यं प्रकृतिर्वशा न च मां तानि कर्माणि निबन्धन्ते धनञ्जय उदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतं महेश्वरं मुमुघाशा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीमाश्रीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सतं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विशतो मुखम् अहं क्रतुरहं यज्ञ स्वधाहम् अहमौषधं मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं हुतं पिताहम् अस्य जगतो माता दाता पितामहं वेद्यं पवित्रम् ओंकारं ऋक्षामयुजरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सहित प्रभस्प्रलयः स्थानं निधानं बीजमव्ययं तमाप्यहम् अहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सच्चाहमर्जुन त्रैविद्या मां सोमपापूत पापा यज्ञैरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्ता स्वर्गलोकं विशालं क्षीणे पुण्यमतिलोकं विशन्ते एवं त्रयीधर्ममनोप्रपन्ना गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् एप्यन्यदेवता भक्ता यजन्ते श्रद्धकायान्विता तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं सर्वयज्ञानां भोक्ता च प्रभुरेव च न तो मामभिजानन्ति तत्त्वेन तश्च वन्ति ते यान्ति देवव्रता देवान् पितॄन्या
प्रतिव्रताः भूतानि यान्ति भूते जायान्ति मज्जायिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्नापि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि सामोऽहं सर्वभूतेषु न मे द्वेषो च न प्रियः ये भजन्ति तुं मां भक्त्या मयि तेषु चाप्यहम् अपि चेत्सु दुराचारो भयन्ते मामनन्यभाक् साधुरेव समगन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति मामी पार्था व्यपाश्रित्य येऽपि पापयोनयः स्त्रियो वैश्या तथा शूद्रा तेऽपि यान्ति परां गतिं किं पुनः ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकमिमं प्राप्य वससु मां मनम्ना भव मद्भक्तो मध्यावधि मां नमस्कुरु मामे वैशेषयुक्तेवम् आत्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोत्सवः श्रीकृष्णार्पणमस्तु। ओम कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।